ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम एते सोमा अभिप्रियमिन्द्रस्य काममक्षरन्न वर्धन्तो अस्य वीर्यं पुनानासश्च मूषदो गच्छन्तो वायुमश्विना तेनो ओधान्तु सुवीर्यम् इन्द्रस्य सोमराधसे पुनानो हार्दिचोदय ऋतस्य योनिमासदम् मृजन्ति त्वादशक्षिपो हिन्वन्ति सप्तधेतयाः अनुविप्रा अमादिषुः देवेभ्यस्त्वामदायकं सृजानमतिमेष्याः संघोभिर्वासयामसे पुनानः कलशेष्वावस्त्राण्यरुषो हरेः परिगव्यान्यव्यता मघो न आपवस्वनो जहि विश्वा अपद्विषाः इन्दो सखा यमाविशा वृष्टिं दिवः परिस्रवद्युम्नं पृथिव्या अधे सहो नः सोमपृत्सुधा आह ऋचक्षसन्त्वा वयमिन्द्रपेतं स्वर्विदं भक्षेमहि प्रजामिषम् ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम।